अथ पञ्चमोऽध्यायः। सूत उवाच अथ तं सुकमासीन उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नम् अपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं। जिज्ञासितम् अधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थैव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तम् तथापि नात्मा परितुष्यते मे। तन्मूलम् अव्यक्तमगाधबोधम् पृच्छामहे त्वात्मभवात्मभूतम्। स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वम् सृजत्यवत्यत्तिगुणैरसङ्गः। त्वम् पर्यटन् अर्क इव त्रिलोकीम् अन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः। स्नातस्य मे न्यूनमलं दिचक्ष्व। श्रीनारद उवाच भवतानुदितप्रायम् यशो भगवतो मलम् येनैवासौ न तुष्येत मन्ये तद्दर्शनम् खिलम्। यथा धर्मादयश्चार्ताः मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वचः चित्रपदम् हरेर्यशो जगत्पवित्रम् प्रगृणीत कर्हिचित् तद्वायसम् तीर्थम् उशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः। तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नैष्कर्म्यम् अप्यच्युतभाववर्जितम् न शोभते ज्ञानमलम् निरञ्जनम्। कुतः पुनः शश्वदभद्रमीश्वरे न चार्पितम् कर्म यदप्यकारणम्। अथो महाभाग भवानमोघदृक् शुचिश्रवाः सत्यरतो धृतव्रतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम्। ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुस्थिता मतिः लभेत वाताहत नौरिवास्पदम्। जुगुप्सितम् धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः। यद्वाक्यतो धर्म इतीतरस्थितो न मन्यते तस्य निवारणम् जनः। विचक्षणो अस्यार्हति वेदितुम् विभोः अनन्तपारस्य निवृत्तितः सुखम् प्रवर्तमानस्य गुणैरनात्मनः। ततो भवान् दर्शय चेष्टितम् विभोः त्यक्त्वा स्वधर्मम् चरणाम्बुजम् हरेः। भजन् अपक्वोत पतेत्ततो यदि यत्र क्व वा भद्रम् अभूदमुष्य किम् को वात्ताप्तो अभजताम् स्वधर्मतः। तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यदः। तल्लभ्यते दुःखवदन्यतः सुखम् कालेन सर्वत्र गभीररंहसा। न वै जनो जातु कथञ्चन व्रजेत मुकुन्दसेव्यन्यवदङ्गसंसृतिम् स्मरन् मुकुन्दाङ्घ्रुपगूहनम् पुनः विहातुमिच्छेत् न रसग्रहो यतः। इदम् हि विश्वम् भगवान् इवेतरो यतो जगत्स्थाननिरोधसम्भवाः तद्धि स्वयं वेद भवांस्ततापि वै
प्रादेशमात्रं भवतः प्रदर्शितम् त्वमात्मनात्मानम् अवेह्य मोघदृक् परस्य पुंसः परमात्मनः कलाम् अजम् प्रजातम् जगतः शिवाय तत् महानुभावाभ्युदयो अधिगण्यताम् इदम् हि पुंसः तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोक गुणानुवर्णनम् अहम् पुरातीत भवे भवम् मुने तास्यास्तु कस्याश्चन वेदवादिनाम् निरूपितो बालक एव योगिनाम् शुश्रूषणे प्रावृषि निर्विविक्षताम् ते मय्यपेताखिल चापलेर्भगे दान्ते अधृतक्रीडनकेऽनुवर्तिनी चक्रुः कृपाम् यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिणी उच्छिष्टलेपाननुमोदितो द्विजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः एवम् प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहम् कृष्णकथाः प्रगायताम् अनुग्रहेण शृणवम् मनोहराः ता श्रद्धया मेनुपदम् विशृण्वतः प्रियश्रवस्यङ्गममाभवद्रुचिः तस्मिंस्तदा लब्धरुचेर्महामुने प्रियश्रवस्य स्खलिता मतिर्मम ययाहमेतत् सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितम् परे इत्थम् शरत्प्रावृषिकावृतू हरेः विशृण्वतो मेनुसवम् यशोमलम् सङ्कीर्त्यमानम् मुनिभिर्महात्मभिः भक्तिः प्रवृत्ता आत्मरजस्तमोपः तस्यैवम् मेनुरक्तस्य प्रश्रितस्य हतैन सह श्रद्दधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानम् गुह्यतमम् यत्तत् साक्षाद्भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहम् भगवतो वासुदेवस्य वेधसः मायानुभावमविदम् येन गच्छन्ति तत्पदम् एतत् संसूचितम् ब्रह्मन् तापत्रयचिकित्सितम् यदीश्वरे भगवति कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानाम् जायते येन सुव्रता तदेव ह्यामयम् द्रव्यम् न पुनाति चिकित्सितम् एवम् नृणाम् क्रियायोगाः सर्वे संसृतिहेतवः त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणम् ज्ञानम् यत्तदधीनम् हि भक्तियोगसमन्वितम् कुर्वाणा यत्र कर्माणि भगवत्शिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यम् वासुदेवाय धीमहि प्रद्युम्नाय अनिरुद्धाय नमः सङ्कर्षणाय च नमो भगवते तुभ्यम् वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिम् अमूर्तिकम् यजते यज्ञपुरुषम् स सम्यग्दर्शनः पुमान् इमम् स्वनिगमम् ब्रह्मन् अवेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यम् स्वस्मिन् भावम् च केशवः त्वमप्यदभ्रश्रुतविश्रुतम् विभोः समाप्यते येन विदाम् बुभुत्सितम् आख्याहि दुःखैः मुहुरर्दितात्मनाम् सङ्क्लेशनिर्वाणम् उशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे 5मोऽध्यायः। श्रीहरये नमः।
श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।